अयि भो सावधानः तिष्ठन्तु। राजाधिराजः राजगम्भीरः त्रैलोक्याधिपतिः देवाधिदेवः दैत्यराजः हिरण्यकशिपुः आगच्छति। विजयतां महाराजा विजयतां, विजयतां महाराजा विजयतां। हा हा हा, अहम् एव सर्वशक्तिमान् अस्मि, अहम् अमरः अस्मि। सत्यं दैत्यराजा, सुराः असुराः यक्षगन्धर्वकिन्नराः भवतः सर्वे भीताः तिष्ठन्ति। भगवन्, देशे सर्वत्र भवतः एव पूजा भवति, अन्यदेवतानां पूजाराधनं न भवति। इतः परं यज्ञभागादिकम् अपि देवेभ्यः न कोऽपि दास्यन्ति। साधु साधु, अयि भो मन्त्रिन्, सर्वत्र जनाः मामेव ध्यायन्ति खलु? देव, सर्वत्र भवतः एव नामकीर्तनं भवति, किन्तु जानामि जानामि, भवान् मम पुत्रस्य विषये वक्तुम् इच्छति खलु? सत्यं देव, मम पुत्रकः एव मम शत्रुः अस्ति, कुलकलङ्कः। सः प्रह्लादः अहर्निशं मम शत्रोः हरेः गुणगानं करोति। स्वामिन्, गजस्य पददलनेन अपि सः जीवति। अहो महदाश्चर्यं! भवदाज्ञया वयम् उत्तुङ्गशिखरात् तं पातितवन्तः, तथापि सः न मृतः। रज्ज्वा बद्ध्वा समुद्रमध्ये क्षिप्तवन्तः, तथापि किं करवाणि एतस्य? आस्तां तावत् उपायः मया चिन्तितः, द्रक्ष्यामि सः कथं जीविष्यति इति। अयि भो अनुजे, होळिके होळिके, कुत्र असि त्वम्? इतः प्रणमामि भ्रातः, कथं मां स्मरसि? किमर्थं दुःखितः भासि? किं कारणम् अस्य दुःखस्य? वद भ्रातः वद। अनुजे, त्वं जानासि एव, मम पुत्रः एव मम शत्रुः जातः। भ्रातः अलं चिन्तय, ब्रह्मणः वरप्रसादात् अग्निः मां न दहति, अहं ज्वालयिष्यामि प्रह्लादम्, आश्वस्तो भव। पितृश्वसा, अयि भो प्रह्लाद, आगच्छ, आवां क्रीडिष्यावः। बाढं, प्रथमं त्वं माम् अन्विष्यसि। साधु। होळिका प्रह्लादस्य नेत्रयोः पट्टिकां बध्नाति, किञ्चित् दूरम् अग्निं प्रज्वालयति, स्वयम् अग्नौ उपविश्य करतलध्वनिना आह्वयति, अत्र अहमस्मि। इतः अहो, तापम् अनुभवामि खलु अहम्? प्रह्लादः अग्निकुण्डस्य समीपं गच्छति, होळिका तम् अङ्गे स्वीकरोति। प्रह्लाद, अहं तव मृत्युः अस्मि, अहं त्वाम् अग्नये दास्यामि। नारायणस्य कृपया प्रह्लादः रक्षितः भवति। ब्रह्मणः वरस्य दुरुपयोगकारणात् अग्निः होळिकामेव ज्वालयति। होळिका अग्निदाहात् आर्तनादं कुर्वती प्राणान् त्यजति। अहो, किमेतत्? होळिका एव दग्धा? ततः प्रविशति प्रह्लादः हिरण्यकशिपुः च। सक्रोधं दन्तान् विघट्टयन्, आहा, नारायण नारायण, दर्शय, कुत्र अस्ति तव नारायणः? तादा, श्रीहरिः तु सर्वत्र अस्ति। किं ते हरिः अत्र अस्ति, तत्र अस्ति, सोपानेषु अस्ति, अथवा अस्मिन् स्तम्भे अस्ति? नूनं हरिः सर्वत्र अस्ति, अस्मिन् स्तम्भे अपि अस्ति। आहा मूढ, पश्य पश्य, अनेन खड्गेन स्तम्भं भङ्क्ष्यामि। हिरण्यकशिपुः स्तम्भं प्रहरति। महता गर्जनेन नृसिंहः स्तम्भात् बहिः आगच्छति। रे पापात्मन्, अद्य तव मृत्युः सन्निहितः, कालोऽहं तव। आदौ आश्चर्येण पश्यति, पुनः कथयति, आहा, असत्यवादिन्, अहं ब्रह्मदेवाद् वरं प्राप्य अमरः अस्मि, त्वामेव मृत्युलोकं
प्रेषयिष्यामि। तस्मिन् सन्ध्याकाले नृसिंहः हिरण्यकशिपुं केशेषु गृहीत्वा कर्षति। रे मूर्खा, अधमा, त्वं ब्रह्मदेवात् वरं प्राप्तवान् असि, तं वरम् अनुल्लङ्घ्य अहं त्वां मारयिष्यामि। राजभवनस्य अन्तः बहिः च एतयोः मध्ये विद्यमानायां देहल्यां तं गृह्णाति। मूढ, पश्य, न त्वमसि भुवि न च स्वर्गे, न वा पाताले न च आकाशे, न गृहाभ्यन्तरे बहिर्भागे वा, नायं दिवसो न वा रात्रिः, नाहं मनुष्यो न च पशुः, न अस्त्रेण न च शस्त्रेण निजनखैः तव वक्षस्थलं विदीर्य हनिष्यामि। प्रभो, क्षमस्व मां, क्षमस्व। अधम, न ते अपराधः क्षम्यः। सिंहगर्जनं कुर्वन् हिरण्यकशिपोः वक्षस्थलं